नमस्कार मित्राणि शुभसन्ध्या। संस्कृत वाङ्मय संस्कृत व्याकरणं पुनश्च संस्कृतशिक्षणसन्दर्भे चर्चा अनन्तरं बहूनां तत्र एकं निवेदनम् आसीत् यत् भवन्तः मानसिकयोग्यता इति सन्दर्भे सत्राणि स्वीकुर्वन्तु इति। अत्यन्तमहत्त्वपूर्णं भागं भवति यतोहि एतस्मात् सन्दर्भात् तु न्यूनातिन्यूनं 25 अङ्काः आगच्छन्ति एव। जनरल् नालेज् पुनश्च साधारणज्ञानं पुनश्च रीजनिङ्ग् एतस्मात् सन्दर्भात् 25 अङ्काः आगच्छति। अतः अत्यन्तमहत्त्वपूर्णं भागं भवति एव। शिक्षाशास्त्री प्रवेशपरीक्षार्थम् ये केऽपि सिद्धतां कुर्वन्ति। अतः चर्चां कुर्मः अद्य मानसिकयोग्यता अधिकारः, यस्य आङ्ग्लभाषया अपि परिभाषा भवति रीजनिङ्ग् इति। तस्य प्रथमभागे अद्य वयम् आल्फाबेटिकल् आर्डर् इत्युक्ते वर्णानां क्रम एतस्मिन् सन्दर्भे चर्चां कुर्मः। अत्यन्तमहत्त्वपूर्णं भागं भवति आल्फाबेटिकल् आर्डर्। एतस्मात् सन्दर्भात् अपि प्रश्नाः अपि आगच्छन्ति। एवं नास्ति यत् केवलम् अत्र चर्चयामः। एतस्मात् सन्दर्भात् न्यूनातिन्यूनं परीक्षासु अङ्कद्वयं भवति एव। अतः अत्यन्तमहत्त्वपूर्णं भवति। पश्यन्तु एकवारम्। आङ्ग्लवर्णमालायां यदा वयं वर्णानां विषये चर्चां कुर्मः तदा एवं रूपेण अस्माकं वर्णाः आगच्छन्ति। आङ्ग्लवर्णमालायां वर्णसङ्ख्या भवति 26। वयं सर्वे जानीमः तत्र आङ्ग्लवर्णमालायां वर्णसङ्ख्या भवति 26। यदा प्रश्नः आगच्छति आङ्ग्लवर्णमालायां वामतः पञ्चमवर्णः कः, तदा कुतः गन्तव्यं? वामतः इत्युक्ते कुतः गन्तव्यम्? एतः गन्तव्यम्। एतः किं करणीयं? वामतः गन्तव्यम्। ए अनन्तरं बि सि डी ई एफ् एवं प्रकारेण गमनं भवति। अत्र प्रश्नः किम् आसीत् मम? आङ्ग्लवर्णमालायां वामतः पञ्चमवर्णः कः? तर्हि अत्र वामतः पञ्चमवर्णः कः भवति? ई वर्णः भवति। अतः सम्यक् उत्तरम् अत्र आगच्छति ई एव। एतत् सर्वं सामान्यरूपेण अवगच्छन्तु एव। वामतः इति वदति चेत् सर्वदा एतः गन्तव्यम्, एतः जेड् पर्यन्तं गन्तव्यम्। यदि दक्षिणतः इति वदति चेत् जेड्तः ए पर्यन्तम् आगन्तव्यम्। इत्युक्ते जेड् इत्यस्य अत्र क्रमः आगच्छति प्रथमः एव। दक्षिणतः इति पृच्छति, दक्षिणतः चतुर्थवर्णः कः अस्ति चेत् तस्मिन् स्थाने 1 2 3 4 इत्युक्ते अत्र सम्यक् उत्तरं भवति डब्ल्यू एव। इत्युक्ते आङ्ग्लवर्णमालायां दक्षिणतः चतुर्थवर्णः कः इत्युक्ते डब्ल्यू इति भवति। वामतः पञ्चमवर्णः कः इत्युक्ते तत्र ई इति आगच्छति। वामतः सप्तमवर्णः कः इदानीम् इति प्रश्नः अस्ति। भवन्तः एतस्य उत्तरं कमेण्ट् बाक्स् मध्ये लिखन्तु। आङ्ग्लवर्णमालायां वामतः सप्तमवर्णः कः भवितुम् अर्हति? तथैव अपर एकः प्रश्नः अपि अस्ति। प्रथमः प्रश्नः लिखन्तु। आङ्ग्लवर्णमालायां वामतः सप्तमवर्णः कः अस्ति? तथैव आङ्ग्लवर्णमालायां दक्षिणतः पञ्चमवर्णः कः अस्ति? एतत् प्रश्नद्वयमेव भवन्तः लिखन्तु। वामतः सप्तमवर्णः तथैव दक्षिणतः पञ्चमवर्णः। एतदेव प्रश्नः मम आसीत्। एतस्य उत्तराणि अपि भवन्तः लिखन्तु एव। पश्यामः कः कियत् समयाभ्यन्तरे एव समाधानं करोति। प्रथमप्रश्नः पश्यन्तु। वामतः सप्तमवर्णः इत्युक्ते अत्र समीचीनम् उत्तरं भवति जि इति। वामतः सप्तमवर्णः अस्ति अत्र जि। तथैव अत्र आसीत् दक्षिणतः पञ्चमवर्णः इत्युक्ते जेड् वै एक्स् डब्ल्यू भी। अत्र सम्यक् उत्तरं भवति भी इति। 1 2 3 4 5 अत्र सम्यक् उत्तरं भवति भी इति। अवगतवन्तः? वामतः नाम एतः गन्तव्यं। वामतः इति पृच्छति चेत् अत्र एतः गन्तव्यं भवति। ए वर्णतः एव गन्तव्यम्। ए बि सि डी ई एवं प्रकारेण गन्तव्यं। दक्षिणतः यदि आगच्छति चेत् जेड् वै एक्स् डब्ल्यू भी यू। एतत् एकं प्रथमं सूत्रम् इति भवन्तः स्मरणे स्थापयन्तु। प्रथमं सूत्रम् अत्र किम् अस्ति? वामतः कः क्रमः भवति, दक्षिणतः कः क्रमः अस्ति, एतत् प्रारम्भिकसमये ज्ञातव्यमेव। वामतः इत्युक्ते एतः गन्तव्यं, दक्षिणतः इत्युक्ते जेड्तः आगमनीयमेव। सूत्रं प्रथमं भवति एव। इदानीं द्वितीयं सूत्रं पश्यन्तु। यथा अत्रापि अहम् उक्तवान् वर्णानां विषये उक्तवान्, अनन्तरं क्रमम् उक्तवान्। परीक्षासु यदि भवन्तः गच्छन्ति प्रश्नद्वयमेवम् आगच्छति। तत्र भवन्तः ए बि सि डी एवं प्रकारे लेखिष्यन्ति। अनन्तरम् अधोभागे तस्य क्रमं स्थापयिष्यन्ति। यथा अत्र अहं स्थापितवान् तथैव कुर्वन्ति चेत् अत्रैव 10 निमेषकालः गच्छति एव। तत्र समयः भवति एव केवलं घण्टाद्वयं भवति। अतः स्वल्पसमयाभ्यन्तरे पुनश्च कलमं पुनश्च कर्गदं न स्पर्शं कृत्वा कथं करिष्यन्ति सरलरूपेण तस्मिन् विषये एव सूचयामि। इदानीं प्रत्येकस्य वर्णस्य पश्यन्तु। यथा अस्माकं संस्कृतवर्णमालायां पञ्चवर्गाः सन्ति क च ट त प। तथैव अत्रापि पञ्चवर्गाः सन्ति। एकमस्ति इ जे ओ टी वै।
यथा तत्र पञ्चवर्गीयाः सन्ति क च ट त प, अत्रापि तथैव किम् अस्ति इ जे तदनन्तरम् इ जे ओ टी वै, एवं प्रकारेण पञ्चवर्गाः सन्ति। पञ्चवर्गेषु एते वर्णाः विभजिताः सन्ति। इ इति वर्णे के आगच्छन्ति ए बी सी डी ई इति नाम वर्णे आगच्छन्ति। जे इति वर्गे एफ जी एच आई जे, ओ इति वर्णे के एल एम एन ओ, तथैव टी इति वर्णे पी क्यू आर एस टी, वाई इति वर्णे यू भी डबल एक्स वाई, एवं प्रकारेण षड्विंशतिवर्णाः पञ्चभागेषु विभक्ताः सन्ति। इदानीं यदि प्रश्नः आगच्छति आङ्ग्लवर्णमालायां सप्तमवर्णः कः अस्ति चेत् तत्र भवन्तः किं कर्तुम् अर्हन्ति, इ इति वर्णस्य क्रमः अस्ति पञ्चम, इदानीं सप्तमवर्णः कः भवितुमर्हति, सप्तमवर्णः जि इति वर्णः भवितुमर्हति। अत्रैव भवन्तः द्रष्टुं पारयन्ति, अत्र सप्तमवर्णः कः भवति, जि इति वर्णः भवति। तथैव यदि अन्य एकं प्रश्नम् आगच्छति चेत् आङ्ग्लवर्णमालायां त्रयोदशवर्णः कः अस्ति चेत् तस्मिन् स्थाने किं करणीयं, पञ्चदशवर्णः कः अस्ति ओ इति पञ्चदश भवति, त्रयोदश इतः ततः पूर्वम् ओ इत्यस्य पूर्वं कः आगच्छति, एन् आगच्छति, ततः पूर्वं एम् आगच्छति, अतः त्रयोदशवर्णः भवति अत्र एम् इति। तथैव यदि प्रश्नः अत्र अस्ति, भवन्तः अपि एतद् न दृष्ट्वा एव वदन्तु, अतः इतः अहं सर्वं मार्जयामि एव। भवन्तः वदन्तु इदानीम् आङ्ग्लवर्णमालायां 18 वर्णः कः अस्ति, आङ्ग्लवर्णमालायां वामतः 18 वर्णः कः अस्ति, आङ्ग्लवर्णमालायां 18 वर्णः कः भवति। सरलरूपेण अत्रापि अत्र अस्ति एव 18 वर्णः भवति एव आर् इति वर्णः। इदानीं सामान्यरूपेण परिवर्तयामि, इदानीं वदन्तु, इदानीम् आङ्ग्लवर्णमालायां वामतः 22तमवर्णः कः भवति, आङ्ग्लवर्णमालायां 22तमवर्णः पश्यन्तु, टी इति अत्र अस्ति 20, टी अनन्तरं यु भी, अतः 22तमवर्णः भवति भी इति, अतः एतत् किञ्चित् स्मरणे स्थापयन्तु एव। तथैव एतत् सूत्रं प्रथमम् आसीत् किं नाम, वामतः गन्तव्यं नाम किं करणीयं, वामतः ए भवति, दक्षिणतः जेड् भवति, जेड् भवति। द्वितीयं सूत्रम् आसीत् किं, द्वितीयं सूत्रम् आसीत् अस्माकं इ जे ओ टी वै, एतत् स्मरणे एतेषां वर्णानां क्रममेव स्मरणाय इ जे ओ टी वै एतदेव किञ्चित् स्मरणे स्थापयन्तु एव। इदानीं तृतीयम् एकं सूत्रं वदामि, भवन्तः पश्यन्तु, वर्णमालायां यदि वयं किं कुर्मः, साक्षात् इ जे ओ टी वै एतत् स्मरामः चेत् अपि कदाचित् कर्तुं शक्नुमः, किन्तु दक्षिणतः पृच्छति, वामतः पृच्छति चेत् इ जे ओ टी वै एतस्य प्रयोगं कर्तुं शक्नुमः। यदि दक्षिणतः प्रश्नम् आगच्छति, आङ्ग्लवर्णमालायां दक्षिणतः दशमवर्णः कः अस्ति, अत्र लिखितमस्ति, तद् वक्तुं शक्नुवन्ति, अन्यथा किं कर्तुं शक्नुवन्ति, एतत् तु न स्मरिष्यन्ति, जेड् वै एक्स् डब्ल्यू यू भी, अरे अस्माकं तु किम् आरोहपद्धतिद्वारा न भवति, साक्षात् एव न गच्छति, विपरीतक्रमेण कथं वा स्मरणं भविष्यति। तदर्थं किं करणीयम्, अत्र भवन्तः पश्यन्तु, प्रत्येकस्य वर्णस्य यदि योजयामः चेत् 27 भवति। यथा पश्यन्तु अत्र 26 पुनश्च एकम् आहत्य 27, तथैव ए इत्यस्य साक्षात् क्रमाङ्कः अस्ति प्रथम, यदि विपरीतक्रमेण आगच्छति चेत् 27, प्रत्येकस्य वर्णस्य अत्रापि 3 24 27, तथैव 11 16 27, तथैव 16 11 योजयामः चेत् 27, तथैव 21 6 योजयामः चेत् 27। अतः वक्तुं शक्नुमः प्रत्येकस्य वर्णस्य यदि योजनं कुर्मः चेत् तत्र किं भवति, 27 भवति। क्रमं योजयामः चेत् विपरीतक्रमं पुनश्च आरोहक्रमम् उभयं क्रमं यदि वयं योजयामः चेत् तत्र क्रमिकसङ्ख्या का आगच्छति, 27 एव आगच्छति। एतत् किञ्चित् स्मरन्तु एव। तस्मिन् समये किं करणीयं, यदि प्रश्नम् अत्र करोति, आङ्ग्लवर्णमालायां दक्षिणतः कः वर्णः अस्ति, दशमवर्णः कः अस्ति, दक्षिणतः कः वर्णः, दशमवर्णः। इदानीं क्षणमेकं, आङ्ग्लवर्णमालायां दक्षिणतः दशमवर्णः कः अस्ति। इदानीं किं कुर्वन्तु, दक्षिणतः इति पृच्छति, अतः 27तः दशम किं वियोगं कुर्वन्तु। इदानीं कः अङ्कः आगच्छति, 17। इदानीं 17 वर्णः कः भवितुमर्हति, 17 वर्णः क्यू इति भवति। पश्यन्तु, दक्षिणतः दशमवर्णः यः, वामतः 17 वर्णः अपि सः भवति। अतः एवं प्रकारेण सरलरूपेण भवन्तः अपि समाधानं कर्तुं शक्नुवन्ति एव। तथैव अन्यमेकं प्रश्नमस्ति, आङ्ग्लवर्णमालायां दक्षिणतः 16 वर्णः कः भवति, दक्षिणतः 16 वर्णः कः भवति।
भवन्तः एतस्य उत्तरं वदन्तु। दक्षिणतः षोडशवर्णकः भवति। पूर्वं दशम आसीत्, इदानीं षोडशवर्णः, षोडश इति वदति। अतः तथैव समानरूपेण कुर्वन्तु। सप्तविंशतितः षोडशम् इदानीं वियोगं कुर्वन्तु। वियोगं कुर्वन्ति चेत् आगच्छति एकादश। इदानीं वामतः एकादशवर्णकः अस्ति, वामतः एकादशवर्णः भवति के। एतत् स्मरणे किञ्चित् स्थापयन्तु एव। दक्षिणतः यः षोडशवर्णः अस्ति, वामतः सः एव वर्णः किं भवति, एकादशवर्णः भवति एव। अतः कुतः नाम अस्माकं वियोगं करणीयं, सप्तविंशतितः। अतः सूत्रतृतीयम् एतत् स्मरणे स्थापयन्तु। यदापि दक्षिणतः प्रश्नम् आगच्छति, सूत्रं तृतीयम्, अत्र अहं सामान्यरूपेण लिखामि एव, क्षम्यताम्, अथा समस्या भवति एव अत्र लेखने काचित्। सूत्रं तृतीयं भवति एव, किमस्ति, दक्षिणतः इति पृच्छति चेत् सप्तविंशतितः एव वियोगं कुर्वन्तु चेत् वामतः वर्णः आगच्छति चेत् सः वर्णः एव सम्यक् उत्तरं भवति। पुनः एकवारं बोधयामि किञ्चित्, अनन्तरम् अग्रे गच्छामः। दक्षिणतः यदा कदापि प्रश्नम् आगच्छति, दक्षिणतः प्रश्नं पृच्छति, दक्षिणतः अयं वर्णः कः वर्णः इति, तस्मिन् स्थाने सप्तविंशतितः तमेव वर्णमेव वियोगं कुर्वन्तु। यथा सप्तविंशतिः अस्ति, अत्र प्रश्नं करोति दक्षिणतः विंशतिवर्णः कः, तस्मिन् स्थाने सप्तविंशतितः विंशतिं वियोगं कुर्वन्तु, आगच्छति सप्त इति। अयं सप्तमवर्णः भवति, वामतः सप्तमवर्णः। वामतः सप्तमवर्णः यः भवति सः एव दक्षिणतः विंशतितमवर्णः भवति एव। एतत् तृतीयं नियमं भवति एव। इदानीम् अग्रे किञ्चित् पश्यामः एव। इदानीं केचन प्रश्नाः सन्ति, तेषां समाधानं सामान्यरूपेण कुर्मः एव। अत्र प्रश्नः अस्ति, प्रथमप्रश्नः अस्ति, आङ्ग्लवर्णमालायां वामतः सप्तमवर्णस्य दक्षिणभागे पञ्चमवर्णः कः भविष्यति। प्रश्नः अस्ति, आङ्ग्लवर्णमाला एषा भवति, अत्र वामतः सप्तमवर्णः, वामतः इत्युक्ते इतः गच्छति एव, वामतः सप्तमवर्णस्य दक्षिणभागे पञ्चमवर्णः कः भविष्यति। एतदर्थमपि एकः नियमः अस्ति, तस्मिन् विषये अग्रे वदामि एव। प्रारम्भिकसमये पश्यन्तु, आङ्ग्लवर्णमालायां वामतः सप्तमवर्णः कः अस्ति, जि इति वर्णः भवति। वामतः सप्तमवर्णः भवति जि एव। अनन्तरं पृच्छति सप्तमवर्णतः दक्षिणभागे पञ्चमवर्णः कः भवति। दक्षिण इत्युक्ते इतोपि अग्रे गच्छति, अष्टम, हेच् ऐ नवम, जे दशम, के एकादश, एल् भवति द्वादश। अतः समीचीनम् उत्तरम् अत्र भवति द्वादश इति। अत्र समीचीनविकल्पकः भवति एल् एव। कथमहम् एतस्य समाधानं कृतवान् एकवारं बोधयामि, पश्यन्तु एव। एतदपि किञ्चित् स्मरणे स्थापयन्तु। यदि प्रश्नः आगच्छति वामतः, पुनश्च यदि प्रश्नं करोति, यथा अत्र प्रश्नः अस्ति, प्रारम्भिकसमये कः अस्ति, वामतः अस्ति, अनन्तरं किम् अस्ति, दक्षिणभागे पृच्छति एव। अतः वामतः पुनश्च दक्षिणतः यदि आगच्छति चेत् तस्मिन् स्थाने योगं कुर्वन्तु। वामस्य दक्षिणस्य वामवर्णस्य पुनश्च दक्षिणवर्णस्य एतयोः संख्यां योगं कुर्वन्तु। यदि दक्षिण पुनश्च वाम आगच्छति तत्रापि योगं कुर्वन्तु। किन्तु यदि वाम अनन्तरं यदि वामवर्णः आगच्छति तस्मिन् स्थाने माइनस् कुर्वन्तु। दक्षिण पुनश्च दक्षिण एतद्वर्णद्वयं यदि आगच्छति चेत् अत्रापि माइनस् भवति। किन्तु विपरीतं यदि आगच्छति, यथा वामतः दक्षिण अथवा दक्षिणतः वाम आगच्छति चेत् तत्र योगं कुर्वन्तु। तथैव अहम् अत्र कृतवान्। आङ्ग्लवर्णमालायाः सप्तमवर्णः कः अस्ति, अनन्तरं पञ्चमवर्णः, सप्तम पञ्च योजयामः चेत् कः संख्या भवति, द्वादश। इदानीं द्वादशसंख्या कः अस्ति, एल् भवति। सरलरूपेण एतत् सूत्रचतुर्थं भवति एव। एतत् चतुर्थं सूत्रमपि स्मरणे स्थापयन्तु एव। एतत् अत्यन्तं महत्त्वपूर्णं भवति, चतुर्थसूत्रमेव। परवर्ती प्रश्नं प्रति गच्छामः। आङ्ग्लवर्णमालायां दक्षिणतः सप्तम अक्षरस्य वामभागे एकादशतमवर्णः कः भविष्यति। अत्र म स्थाने भ इति अभवत् एव, सम्भ्रमवशादेव म स्थाने भ इति वर्णः अभवत् एव। अत्र प्रश्नं करोति, आङ्ग्लवर्णमालायां दक्षिणतः इत्युक्ते इतः गच्छति एव, साक्षात् अग्रतः न आगच्छति, जड्तः गच्छति। आङ्ग्लवर्णमालायां दक्षिणतः सप्तम अक्षरस्य वामभागे, दक्षिणतः सप्तम अक्षरस्य वामभागे कः वर्णः भविष्यति। किं करणीयमस्ति, प्रारम्भिकसमये दक्षिण वदति, अनन्तरं वाम वदति, अतः अस्मिन् क्षेत्रे किं भवति, योगः भवति। सप्तम अस्ति, पुनश्च अस्ति एकादश, सप्तम एकादश योजयामः चेत् अष्टादश भवति। इदानीं किं कुर्वन्तु, दक्षिणतः पृच्छति, अतः किं कुर्वन्तु, सप्तविंशतितः वियोगं कुर्वन्तु। सप्तविंशति माइनस् भवति, क्षम्यताम् एकं क्षणं,
हाँ, सप्तविंशति माइनस् अष्टादश वियोगं भवति चेत् कः अंशः आगच्छति एव अत्र नवम नव अष्टादश सप्तविंशतिः भवति अतः 9 आगच्छति अतः वामतः नवमवर्णः कः अस्ति वामतः नवमवर्णः अस्ति ऐ इति अतः भवन्तः अपि अत्र सम्यक् रूपेण चिन्तयामि समाधानम् अभवत् भवन्तः अपि अवगतवन्तः इति कथं करणीयं पुनश्च एकवारं श्रावयामि पुनश्च सम्पूर्णम् एव श्रावयामि प्रारम्भिकसमये प्रश्नं पश्यन्तु आङ्ग्लवर्णमालायां दक्षिणतः इति वदति जेड्तः गन्तव्यम् अस्ति अनन्तरं वदति सप्तम अक्षरः स्थापयन्तु अत्र अनन्तरं वदति वामभागे चेत् किं भवति अत्र प्लस् भवति दक्षिण प्लस् वाम आगच्छति चेत् प्लस् भवति कः वर्णः अस्ति एकादशतमः अतः सप्तम प्लस् एकादश योजयामः चेत् आगच्छति क्रमाङ्कः अष्टादश इति इत्युक्ते दक्षिणतः अष्टादशवर्णः कः अस्ति इति पृच्छति प्रश्नः दक्षिणतः तु वयं स्मरणे न स्थापयामः जड्तः ए पर्यन्तं वर्णानां क्रमः तु अस्माकं स्मरणे न भवति तदर्थं वयं किं कुर्मः सप्तविंशतितः वियोगं कुर्मः सप्तविंशतितः यदि वयम् अष्टादशं वियोगं कुर्मः चेत् तत्र उत्तरम् आगच्छति नवमः इत्युक्ते वामतः नवमवर्णः कः अस्ति इति स्मरणीयमेव वामतः नवमवर्णः भवति ऐ अतः सम्यक् उत्तरम् अत्र भवति ऐ इति अग्रे गच्छामः परवर्ती प्रश्नं प्रति आङ्ग्लवर्णमालायां वामतः पञ्चदशतम अक्षरस्य वामभागे चतुर्थवर्णो को भविष्यति प्रश्नमेकवारम् अवगच्छन्तु एव आङ्ग्लवर्णमालायां वामतः चेत् इतः गच्छति वामतः पञ्चदश अक्षरस्य पञ्चदश इत्युक्ते पञ्चदशमेव स्थापयन्तु अनन्तरं भवति वामभागे समानरूपेण आगच्छति चेत् किं भवति माइनस् भवति पञ्चदशतः माइनस् भविष्यति कः भविष्यति इदानीं चतुर्थवर्णः वामभागे चतुर्थ पञ्चदशतः चतुर्थम् इदानीं वियोगं कुर्वन्ति चेत् कः वर्णः आगच्छति एकादश इति वामतः पञ्चदशवर्णः कः अस्ति इदानीम् ओ इति अस्ति ततः चत्वारि माइनस् कुर्वन्तु चेत् एकादशवर्णः कः अस्ति के भवति अतः समीचीनम् उत्तरम् अत्र भवति के इति पुनश्च एकवारमेव बोधयामि पश्यन्तु अत्यन्तं सरलः अस्ति एकवारम् एतस्य यानि सूत्राणि अहं प्रारम्भिकसमये उक्तवान् तत्सर्वम् एकवारं स्मरन्ति चेत् एतत् सर्वम् अत्यन्तं सरलं भवति आङ्ग्लवर्णमालायां वामतः चेत् इतः गच्छति तत्र वदति पञ्चदशतम अक्षरम् इत्युक्ते पञ्चदशमेव स्थापयन्तु तदुपरान्तं वदति वामभागे इत्युक्ते वामः वारद्वयम् आगच्छति चेत् किं भवति माइनस् भवति कः वर्णः चतुर्थवर्णः चेत् पञ्चदश माइनस् चत्वारि कः वर्णः आगच्छति एकादश इदानीं वामतः एकादशवर्णः कः अस्ति चेत् तद्भवति के इति इजोट् एतदपि स्मरणे स्थापय इजोटि इ जे दशमे अस्ति चेत् एकादशवर्णः कः भवति इत्युक्ते तत्र एकादशवर्णः आगच्छति के वर्णः इति अस्तु अवगतवन्तः अत्र सम्यक् उत्तरं भवति के इति भवन्तः अपि उत्तराणि कामेण्ट् बाक्स् मध्ये अपि लिखन्तु एव चतुर्थम् उदाहरणम् अस्ति आङ्ग्लभाषायां दक्षिणतः नवदशतम अक्षरस्य दक्षिणभागे एकादशतमवर्णः कः भविष्यति एकवारं पुनश्च प्रश्नम् अवगच्छन्तु आङ्ग्लवर्णमालायां दक्षिणतः चेत् इतः गच्छति कः वर्णः नवदशतम इत्युक्ते 19 वर्णः अस्ति वर्णसङ्ख्या अस्ति 19 अनन्तरं पृच्छति नवदशतम अक्षरस्य दक्षिणभागे चेत् माइनस् एव पुनश्च कः वर्णः एकादश चेत् कः आगच्छति अष्टम इति स्मरन्तु एव किञ्चित् अहं किं कृतवान् प्रारम्भिकसमये अत्र किम् अस्ति दक्षिणतः चेत् जेड्तः गन्तव्यं नवदश पुनश्च दक्षिणभागे इति पृच्छति चेत् तत्र माइनस् कृतवान् कः वर्णः भवितुमर्हति एकादश 19 माइनस् एकादश इत्युक्ते 11 19 माइनस् 11 = 8 आगच्छति अतः अष्टमवर्णः कः अत्र प्रश्नमस्ति दक्षिणभागस्य अष्टमवर्णः कः अस्ति इति दक्षिणभागः अस्ति चेत् किं करणीयमस्ति सप्तविंशतितः यः वर्णः अस्ति सः माइनस् भवेत् एव सप्तविंशतितः यदि अष्टमं माइनस् कुर्मः चेत् वर्णः आगच्छति नवदश इति वामतः नवदशवर्णः कः अस्ति एकवारं पश्यन्तु अत्र 20 मध्ये आगच्छति टी चेत् तत्र नवदशवर्णः एस् भवति अवगतवन्तः इति चिन्तयामि एकवारं पुनश्च सामान्यरूपेण बोधयामि कथं किं भवति इति पश्यन्तु प्रश्नः अस्ति दक्षिणभागे इति अतः जेड्तः गन्तव्यम् अनन्तरं किं वदति नवदशतम अक्षरः दक्षिण अनन्तरं यदि दक्षिण आगच्छति चेत् किं करणीयं माइनस् पुनश्च दक्षिण अनन्तरं वाम आगच्छति चेत् प्लस् भवेत् एव अत्र प्रारम्भिकसमये दक्षिणतः नवदशतमवर्णः लिखितवान् नवदश पुनश्च भवति दक्षिणभागे इदानीं माइनस् कुर्वन्तु
कः वर्णः इति पृच्छति एकादशतमः वर्णः भवति चेत् को भविष्यति 11 माइनस 19 माइनस 11 आगच्छति अष्टम इति 8 इति यतोहि दक्षिणतः इति प्रश्नमस्ति अतः इदानीं किं कुर्वन्तु क्षम्यतां दक्षिणतः अस्ति चेत् सप्तविंशतितः अष्टमं माइनस् कुर्वन्तु उत्तरम् आगच्छेत् नवदश नवदश कुत्र भवति इजोटि सूत्रं योजयतु टी इति वर्णः आगच्छति विंशतितमे वर्णे तर्हि नवदशवर्णः भवति एव एस् अतः सम्यक् विकल्पः अत्र भवति एस् इति अतः सम्यक् विकल्पः भवति सम्यक् उत्तरं भवति एस् इति एव अत्र सम्यक् उत्तरं भवति एव अग्रे पश्यामः परवर्ती पञ्चमम् उदाहरणं प्रति गच्छामः अयं पञ्चमम् उदाहरणमस्ति अनन्तरमेव केवलं परीक्षोपयोगिनः प्रश्नाः सन्ति एव पुनश्च स्वपि आल्फाबेटिकल् आर्डर् सन्दर्भे अपि प्रश्नं भविष्यति तद् मोक् टेस्ट् रूपेण भविष्यति तस्य लिङ्क् अपि अहं समूहेषु अपि प्रेषयिष्यामि एव पञ्चमप्रश्नः अस्ति आङ्ग्लवर्णमालायां जीरो इत्यस्य वामभागे कः वर्णः भविष्यति जीरो इत्युक्ते ओ इत्यस्य वामभागे प्रश्नम् एकवारम् अवगच्छन्तु पुनश्च अत्र प्रश्नः भवति आङ्ग्लवर्णमालायां ओ इत्यस्य वामभागे चतुर्थवर्णः कः भविष्यति इति एतद् ओ इत्यस्य क्रमम् अवगच्छन्तु एव 15 अस्ति अनन्तरं किं वदति पुनश्च वामभागे इत्युक्ते इतः वामभागं प्रति गच्छति पुनश्च वामभागे चेत् ओ इति वर्णस्य भवति 15 माइनस् 4 आङ्ग्लवर्णमाला इत्यस्य वामभागे ओ इत्यस्य अत्र सामान्य प्रश्नम् अपि विलुप्तः जातः आङ्ग्लवर्णमालायाम् ओ इत्यस्य वामभागे चतुर्थवर्णः कः अस्ति इति प्रश्नमस्ति एव 15 माइनस् 4 भवति चेत् 11 आगच्छति अतः 11 वर्णः भवति अत्र के इति अत्र समीचीनम् उत्तरं किं भवति समीचीनम् उत्तरम् अत्र भवति के इति यतोहि ओ इत्यस्य पूर्वं यदि गच्छामः चेत् तत्र 11तमवर्णः के इति भवति एव सम्प्रति केचन परीक्षा उपयोगी प्रश्नान् एव चर्चयामः एव पश्यन्तु आङ्ग्लवर्णमालायां भवतः वामतः दशम अक्षरस्य दक्षिणे नवमवर्णः कः भविष्यति प्रश्नं सम्यक् रूपेण अवगच्छन्तु अनन्तरम् उत्तरं लिखन्तु आङ्ग्लवर्णमालायां भवतः वामतः इत्युक्ते वर्णमालायाः अपि वामतः एव इतः गच्छति प्रश्नः अस्ति भवतः वामतः दशम अक्षर दशम अनन्तरं वदति दक्षिणे नवम 10 + 9 करोतु इदानीं योजयतु संख्या आगच्छति 19 अतः प्रश्नः अत्र अस्ति 19 वर्णः कः अस्ति अतः समीचीनम् उत्तरम् अत्र भवति एस् अतः सम्यक् विकल्पः बी एव भवति अत्र सम्यक् विकल्पः भवति बी इति परवर्ती प्रश्नं प्रति गच्छामः अवगतवन्तः इति चिन्तयामि सर्वे अत्यन्तं सरलः प्रश्नः आसीत् एव उत्तराणि अपि भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु पुनश्च एकवारं बोधयामि वर्णमालायाः वामतः दशम अक्षरं भवति दशम इति लिखन्तु अनन्तरं किं पृच्छति दक्षिणभागे वामानन्तरं दक्षिण आगच्छति चेत् प्लस् करोतु नव इति भवति अतः 10 + 9 = 19 वर्ण एस् भवति एव अग्रे पश्यामः द्वितीयप्रश्नः अस्ति आङ्ग्लवर्णमालायां वामतः अष्टम अक्षरस्य दक्षिणभागे दशमवर्णः कः भविष्यति तथैव अस्ति वामतः भवति इतः गच्छति अतः वामतः अष्टम अक्षर 8 पुनश्च दक्षिणभागे दशमवर्णः पुनश्च 10 8 + 10 योजयामः चेत् 18 आगच्छति एव वामतः अष्टम अक्षरस्य दक्षिणभागे दशमवर्णः 8 + 10 किम् आगच्छति 18 एव 18 एव आगच्छति अतः प्रश्न 18तमवर्णः कः अस्ति आर् भवति अतः सम्यक् विकल्पः अत्र भवति आर् इति अत्यन्तं सरलाः प्रश्नाः सन्ति एव भवन्तः अपि एतस्य उत्तराणि अधोभागे अपि लिखन्तु एव अन्ते अपि कियत् अङ्कान् आनयन्ति तदपि श्रावयन्तु सूचयन्तु आङ्ग्लवर्णमालायां दक्षिणतः पञ्चम अक्षरस्य वामभागे 11 वर्णः कः भविष्यति पश्यन्तु दक्षिणतः वदति चेत् इतः गच्छति क्रमः दक्षिणतः पञ्चम अक्षरस्य प्रारम्भिकसमये पञ्चम लिखन्तु अनन्तरं किं भवति वामभागे दक्षिणानन्तरं पुनश्च वाम आगच्छति चेत् तत्र प्लस् भवति एव 11 योजयामः चेत् 16 आगच्छति यतोहि विपरीतक्रमः अस्ति अतः अत्र किं भवति 27तः 16 माइनस् करोतु आगच्छति कः अङ्कः 11 अतः वामतः 11 वर्णः कः अस्ति पश्यन्तु एकवारं वामतः 11 वर्णः कः भवति के भवति एव अतः सम्यक् उत्तरम् अत्र भवति के इति
अवगन्त अथवा पुनश्च एकवारं बोधयामि। अस्तु, पुनश्च एकवारं बोधयामि। आङ्ग्लवर्णमालयं दक्षिणतः पञ्चम अक्षर, अतः पञ्चम इति लिखन्तु प्रारम्भिकसमये। अनन्तरं वामभागे इति भवति, अतः प्लस् करोतु। कियत् प्लस् करोतु? एकादशं प्लस् करोतु। योजयति चेत् 16 वर्णः आगच्छति। यतोहि दक्षिणतः इति गच्छति, अतः 27तः मैनस् करणीयम्। यदि दक्षिणतः प्रश्नं गच्छति चेत् तत्र किं करणीयं? 27तः मैनस् करणीया या संख्या आगच्छति। 27 - 16 = 11। वामतः 11 क्रमः यः अस्ति, अथवा वामतः 11 वर्णः यः भवति, सः एव वर्णः अत्र 16 वर्णः अस्ति। अतः सम्यक् विकल्पः अत्र के। सम्यक् उत्तरम् अत्र भवति डी एव। परवर्ती प्रश्नं प्रति गच्छामः। आङ्ग्लवर्णमालायां दक्षिणतः सप्तम अक्षरस्य वामभागे 11 वर्णः कः भविष्यति? किञ्चित् स्मरणे स्थापयन्तु, मुखेषु एव काल्कुलेशन् कुर्वन्तु। दक्षिणतः सप्तम इत्युक्ते सप्तमः, वामभागे 11 इत्युक्ते वामतः अस्ति, अतः प्लस् 11 इत्युक्ते आहत्य संख्या भवति 18। 18 अस्ति, अतः 27तः 18 मैनस् करोतु। क्षणमेकं, 27तः 18 मैनस् भविष्यति। हाँ, 27तः 18 मैनस् भवति चेत् अङ्कः आगच्छति एव नवमः इति। अत्र कः अङ्कः आगच्छति? नवमः इति आगच्छति। अतः वामतः नवमवर्णः कः अस्ति? वामतः नवमः भवति ऐ एव। यथा दक्षिणतः 18 यः, सः एव वामतः नवमः भवति एव। अतः सम्यक् उत्तरम् अत्रापि तथैव डी विकल्पः एव अस्ति एव। भवन्तपि सम्यक् रूपेण एतस्य प्रत्येकस्य प्रश्नस्य अपि उत्तराणि वदन्तु एव। उत्तरकरणात् पूर्वं कदापि विकल्पान् न पश्यन्तु। यथा अहम् इदानीं पर्यन्तं विकल्पं न पश्यामि, प्रारम्भिकसमये समाधानं करोमि, अनन्तरं विकल्पान् प्रति गच्छामि एव। परवर्ती प्रश्नः अस्ति। आङ्ग्लवर्णमालायां वामतः 18 अक्षरस्य वामभागे सप्तमवर्णः कः भविष्यति? आङ्ग्लवर्णमालायां वामतः 18 अक्षर, अस्य इति भवति एव 18 इतः गच्छति। अतः 27 मैनस् न करणीयमस्ति। वामतः 18 अक्षरस्य वामभागे, पुनश्च वामभागे चेत् मैनस् सप्तम 07 भवति एव अत्र। इदानीं मैनस् करोतु। 18तः सप्तम मैनस् करोति चेत् अत्र आगच्छति 11 एव। अत्र सम्यक् विकल्पः भवति 11। वामतः 11 वर्णः कः भवति चेत् तत्र वामतः 11 वर्णः भवति एव के। अतः सम्यक् विकल्पः अत्र यदि वदामः चेत् सम्यक् विकल्पः भवति ए आप्शन् एव। सर्वदा यदा कदापि भवन्तः रीजनिङ्ग् मध्ये उत्तराणि आनेतुं गच्छन्ति, कदापि प्रारम्भिकसमये विकल्पान् न पश्यन्ति। यदि विकल्पान् पश्यन्ति चेत् बहु तत्र क्लेशः भवति। अतः प्रारम्भिकसमये उत्तरम् आनयन्तु, अनन्तरं विकल्पं प्रति गच्छन्तु एव। परवर्ती प्रश्नं प्रति गच्छामः। 16 प्रश्नः अस्ति। आङ्ग्लवर्णमालायां वामतः 19 अक्षरं, वामतः चेत् इतः गच्छति। कः अक्षरः अस्ति इति वदति? 19 अक्षरः। अक्षरस्य वामभागे 11 वर्णः, वामतः 11। इदानीं 19तः 11 मैनस् करोतु। कः वर्णः आगच्छति? अष्टम आगच्छति। कः आगच्छति? अष्टम इति 8 आगच्छति एव। अतः वामतः अष्टमवर्णं पश्यतु, कः भवति? वामतः अष्टम अक्षरः हेच् इति भवति। अतः पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति आङ्ग्लवर्णमालायां वामतः 19 अक्षरस्य वामभागे 11 वर्णः कः भवति? हेच् इति भवति। अतः समीचीनम् उत्तरं भवति अत्र हेच् इति। परवर्ती समये 7मं प्रश्नं पश्यामः। आङ्ग्लवर्णमालायां दक्षिणतः 19 अक्षरस्य दक्षिणे सप्तमवर्णः कः भविष्यति? अत्र दक्षिणतः कः वर्णः भवति? 19 वर्णः, अतः 19 लिखतु प्रारम्भिकसमये। अनन्तरं किं वदति? दक्षिणभागे सप्तमः, दक्षिण पर अनन्तरं दक्षिण आगच्छति चेत् मैनस्, दक्षिणतः सप्तम, अतः इदानीं सप्तमं मैनस् करोतु। 19तः सप्तमं मैनस् भवति चेत् 12 आगच्छति। इदानीं यतोहि दक्षिणः आरम्भे पृच्छति, दक्षिणतः पृच्छति, जेटतः पृच्छति, अतः 27तः मैनस् करोतु। कं मैनस् करोतु? 12 आगच्छति वर्णः संख्या 15। वामभागतः 15 वर्णः कः अस्ति? ओ अस्ति। अतः समीचीनम् उत्तरम् अत्र भवति। क्षणमेकं, हाँ सम्यक् एव, अहमपि किञ्चित् कन्फ्यूस् अभवम् एव। अत्र पश्यन्तु, ओ इति विकल्पः अस्ति वा? नास्ति। अत्र सम्यक् विकल्पः अत्र भवति डी, एतेषु कोऽपि नास्ति इति। यदि विकल्पेषु न भवति चेत् एतदेव चयनं कुर्वन्तु, एतेषु कोऽपि नास्ति इति। सम्यक् उत्तरं किं भवति? अत्र ओ एव। परवर्ती प्रश्नं प्रति गच्छामः। भवन्तः उत्तराणि कामेण्ट् बाक्स् मध्ये लिखन्तु एव। आङ्ग्लवर्णमालायां दक्षिणतः 20तम अक्षरस्य दक्षिणे सप्तमवर्णः कः भविष्यति?
आङ्ग्लवर्णमालायां दक्षिणतः 20तम अक्षरस्य दक्षिणे सप्तमवर्णः कः भविष्यति? प्रारम्भिकसमये दक्षिण इति वदति इत्युक्ते इतः गच्छति, जड्तः गच्छति। दक्षिणतः 20, यतः 20 एव लिखतु। अनन्तरं पुनश्च दक्षिण इति वदति चेत् मैनस् पृच्छति 7, 20तः 7 गच्छति चेत् 13 आगच्छति। कः वर्णः इति पृच्छति चेत् तत्र किं भवति? दक्षिणतः अस्ति, अतः 27तः 13 मैनस् करोतु, आगच्छति 14। अतः पश्यन्तु अत्र 14 वर्णः कः अस्ति? एन् इति अस्ति। अतः समीचीनम् उत्तरम् अत्र भवति एन्। षि विकल्प एव अत्र सम्यक् विकल्प एव भवति एव। तथैव परवर्ती प्रश्नं प्रति गच्छामः। आङ्ग्लवर्णमालायां वामतः 8 तथा 20तम अक्षरस्य मध्ये कति वर्णाः सन्ति? किञ्चित् एतत् अवगच्छन्तु एव। अत्र प्रश्नः अस्ति एवं प्रकारेण, आङ्ग्लवर्णमालायाः वामतः 8 इत्युक्ते 8 इति लिखतु अत्र। वामतः इत्युक्ते एतः गच्छति, तथा 20तम अक्षरमध्ये 20तम अक्षर इत्युक्ते -20 करोतु इदानीं, क्षणमेकं, 8 - 20 इदानीं करोतु एव। पुनश्च अग्रे यतोहि किं वदति? वामतः 8 तथा 20तम अक्षरस्य इत्युक्ते 20 इत्युक्ते वामतः एव 20 अस्ति। अतः 20 - 18 कुर्मः चेत् कः वर्णः आगच्छति? अत्र पश्यन्तु 8 इति अस्ति, पुनश्च 20 इति अस्ति। एतयोः मध्ये कति वर्णाः सन्ति इति प्रश्नं करोति एव। 20 8 यदि मैनस् कुर्मः चेत् कः वर्णः भवति? योजयन्तु प्रारम्भिकसमये, क्षणमेकम् अत्र सरलरूपेण बोधयामि। 20 पुनश्च 8 योजयामः चेत् कः भवति? 28 आगच्छति। आहत्य संख्या कः भवति अत्र? 27। अतः 28 - 27 चेत् 1 न्यूनं भवेत् एव। 20 8 मध्ये संख्या मध्ये कः प्रभेदः अस्ति? 12 - 1 11। सम्यक् विकल्पः अत्र भवति। कति वर्णाः सन्ति? 11 वर्णाः सन्ति। यतोहि भवन्तः अत्र 8 त्यजन्ति, 20 त्यजन्ति, मध्ये गणनां कुर्वन्तु। 1 2 3 4 5 6 7 8 9 10 11। अतः सम्यक् अत्र किं भवति? 11 वर्णाः सन्ति एव। यतोहि वयं हेच् पुनश्च टि वर्णद्वयं त्यजामः चेत् वर्णसंख्या भवति अत्र 11 एव। अतः समीचीनविकल्पः अत्र भवति 11 इति। द्वितीयविकल्पः समीचीनं भवति। मित्राणि, पुनश्च मिलामः आगामि सत्रे। तत्र इतोपि केचन प्रश्नानां विषये चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः, पुनः मिलामः। यदि सत्रं सम्यक् अस्ति तर्हि अन्येषामपि शेर् कुर्वन्तु।